प्रार्थनां करोतु कृपया। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम। नमः सर्वेभ्यः पुनरेकवारं। तर्हि द्विकर्मकधातूनां विषये अस्माकं किञ्चित् अध्ययनम् अभवत् गतकक्षायां। तस्य विषये च किञ्चित् गृहपाठमपि दत्तवान् अहं। कृतं वा गृहपाठस्य विषये प्रश्नाः? कृतं वा गृहपाठम्? आं कृतम्। अस्तु तर्हि कृतवती। भवती न कृतवती, अस्तु। आम्, सन्देहः अस्ति महोदय, हा प्रश्नाः वदतु, सन्ति तत्र तत्र कृपया वदतु। अ, तत्र जयति अस्ति, उदाहरणार्थं जयति अहं लिखितवान् सहनशीलता मनुष्यम् अवगुणं जयति, मनुष्ये अवगुणं जयति इति लिखितवान्। हा, समीचीनमस्ति वा तत्र? दर्शयितुं शक्यते वा महोदय? आम्। दर्शयतु कृपया। कुत्र शेर् कृतवान्? Browser doesn't support sharing. Browser doesn't support sharing. ओह, इति तथा वा? हा, तर्हि लिखामि वा वाक्यं तर्हि? अस्तु। हा, भवान् चैट् वदतु। विंडो मध्ये कापी पेस्ट कर्तुं शक्नोति। हा, किं किं भवति? चैट् विंडो मध्ये कापी पेस्ट कर्तुं शक्नोति। तथापि शक्यं। तथा करोति वा भवान्? क्षम्यतां महोदय, डिस्कनेक्ट् अभवत्। भवत्याः सूचना अस्ति चाट् विण्डो मध्ये अपि कापि पेस्ट् कर्तुं शक्नुमः इति। अहं वदामि महोदय, सरल एव अस्ति। सरलैव अस्ति। हा, एकनिमिषम् अत्र लिखामि। हा, वदतु तर्हि। सहनशीलता मनुष्ये अवगुणं जयति। सहनशीलता मनुष्ये किम् अत्र अवगुणं। मनुष्यम् अवगुणं जयति। अवगुणम् इति प्राधान्यकर्म कर्म शब्दः अस्ति, कर्मः अस्ति। हम्म, तत्र तर्हि मनुष्ये मनुष्यं समीचीनं वा? इति प्रश्नः खलु? अस्तु, आम्। तर्हि सहनशीलता अत्र मनुष्य इत्यस्य स्थाने मनुष्यम् इति कर्मकारकसंज्ञा भवति वा न वा इति। अस्तु, आम् आम्। हा, तर्हि जयति तस्य किं जयति? जी धातोः साधारणतया किं भवति? रामः रावणं जयति, टु विन्, हा, तत्र टु काङ्कर्। सत्यं। तर्हि सामान्यतया किं कारकं परस्मैपदी तत्र? परस्मैपदी धातु एव। रामः रावणं जयति इति वा जयते जयति इति किं किम् उक्तवान् भवान्? जयति एव जयति समीचीनं। परस्मै। जयति। अस्तु, तर्हि आम्, तथैव। तर्हि जयति इत्यस्य मनुष्ये इत्युक्ते किम्? मनुष्ये यदि मनुष्ये इत्युक्ते मनुष्यस्य मानवस्य इति भवति खलु? मनुष्ये अवगुणं भवति, मनुष्यस्य अवगुणं भवति, मनुष्ये अवगुणं भवति। अत्र सहनशीलता किञ्चित् जयति। आम्, आम्, अवगुणं जयति। किञ्चित् प्राप्नोति। अस्तु। सत्यं, जयति इत्यनेन कस्यचित् पराभवः कस्यचित् जयः तेन किञ्चित् प्राप्तः भवति खलु? तर्हि सहनशीलता अवगुणं जयति। उत्तमम्। अवगुणं जयति, गुणं जयति खलु? अवगुणं
अवगुणम् इत्युक्ते दुर्गुणं वा दुर्गुणम्। अवगुणं? दुर्गुणं। हा, दुर्गुणं जयति इत्युक्ते पराभवः कस्य अत्र? दुर्गुणस्य। तथा चिन्तनं भवतः खलु। तर्हि अत्र सहनशीलता प्रायः जयति इत्यस्य उदाहरणानि द्रक्ष्यामः चेत् किं जयति इति। उदाहरणार्थं रावणः सीतां न जयति, तथा न वदामः। युद्धप्रसङ्गे यथा कस्यचित् विषये युद्धः अभवत्, तर्हि रामः रावणं जयति समीचीनं वा? लङ्कां जयति इति, किञ्चित् प्राप्नोति सः। आम् तदेव वा? ओके। सीतां जयति। युद्धे अपि महोदय वदतु। रामः रावणं युद्धं जयति अथवा युद्धे जयति? न, तत्र अभिभवति इति भिन्नं। कस्यचित् पराभवं कृत्वा विजयं प्राप्नोति, तादृशम् अत्र प्रायः जयति इत्यस्य तादृशमपि भवेत्, किन्तु अत्र द्विकर्मकः यत्र भवति, द्विकर्मकधातुः, तत्र सामान्य उदाहरणम् अत्र किं दत्तमस्ति अहं पठामि। चैत्रः देवदत्तात् शतं जयति। शतम् इत्युक्ते 100। चैत्रः इति कश्चन जनः, देवदत्तः इति कश्चन न जनः, तेषु किञ्चित् ग्याम्लिङ्ग् चिन्तयतु, किञ्चित् चिन्तयतु। 100 जयति, he wins 100, चैत्रः। कस्मात्? देवदत्तात्। तर्हि रामः रावणात् सीतां जयति, उदाहरणार्थम्। तत्र द्विकर्मकधातुप्रयोगः। कस्मात् किं जयति इति उदाहरणम्। चैत्रः इति कश्चन जनः, अस्यैव धातोः अन्यत् रूपं भवितुम् अर्हति, न जाने, किन्तु अत्र द्विकर्मकत्वं चिन्तयित्वा उदाहरणं चिन्तयामः चेत्, कश्चन जनः चैत्रः, सः देवदत्तात् 100 जयति इति उदाहरणम्। कस्मात् किं जयति? देवदत्तात् 100 जयति। अत्र पर्यायेण किं भवितुमर्हति इत्युक्ते देवदत्तात् इत्यस्य स्थाने देवदत्तम्। तावत्। महोदय प्रश्नः अस्ति। अधिकरणम् एव वयं प्रयोगं कुर्मः वा? अस्मिन् उदाहरणे वा? आम् चिन्तयामि। यत्र युद्धं जयति, युद्धे जयति इति एक्साम्पल् फार् अधिकरणं द्विकर्मक युद्धे। तथा तत्र युद्धे इत्यस्य द्विकर्मत्वं भवति वा न वा इति प्रश्नः। अधिकरणत्वं तु भवति एव। यथा वदामः, पाण्डवाः कुरुक्षेत्रे युद्धं जयन्ति, अर्जुनः युद्धे कुरुक्षेत्रे युद्धं जयति। तर्हि कुरुक्षेत्रे इति अधिकरणं तु भवति एव, किन्तु अत्र जी धातोः द्विकर्मत्वं प्रयुज्यते वा न वा इति प्रश्नः। तर्हि जी धातुः, तत्र सामान्य उदाहरणानि यानि दत्तानि अत्र, तत्र तथा न दृष्टं। तर्हि यदि अस्य सूत्रस्य प्रयोगं कृत्वा किं भवितुमर्हति, तत्र अर्जुनः कुरुक्षेत्रं युद्धं जयति, समीचीनं न भासते खलु? न भासते। किन्तु एतत् यदि चिन्तयामः, चैत्रः देवदत्तात् 100 जयति, चैत्रः देवदत्तं 100 जयति। उत्तमः प्रश्नः। रामः रावणात् लङ्कां जयति, आम्, सत्यं। तर्हि तत्र रामः रावणं लङ्कां जयति, सः रावणम् अपि जयति, लङ्कामपि जयति। तादृशं। तस्मिन् उदाहरणे जी धातोः
द्वयोः अपि कारकयोः साक्षात् सम्बन्धः चिन्तयितुं शक्नुमः। रामः तत्र रावणं जयति, लङ्कामपि जयति। महोदय हा हा वदतु। महोदय अपदान्तो तु एक सरलमस्ति सत्यं सत्यं। विकर्मक धातु, आम् परन्तु अधिकरणं नाट् सो क्लियर्। सत्यं सत्यम्। अधिकरणस्य उदाहरणानि किं दत्तानि इत्युक्ते, कृषिकः ग्रामे अजां नयति, नी धातुः। प्रायः यत् तत्र दुह्या च पच दण्ड रुधि प्रच्छी किमस्ति अग्रे, जीवृषास्जी मत्मुषां कर्मयुत् स्यादकथितं तथा स्यान्नीर क्रश्वहाम् इति सूत्रं खलु श्लोकः। तत्र द्वितीय अन्तिमे पादे ये चत्वारः धातवः सन्ति, नी र कृष् कृष् वः, एतेषां धातूनां प्रयोगे तत्र अधिकरणं दृश्यते। ओके। प्रायः प्रामुख्येन अन्यत्र कुत्रापि भवतां समीपे प्रयोगविस्तरः इति ग्रन्थः अस्माभिः पूर्वं पठितमस्ति, अस्ति वा सर्वेषां हस्ते? कर्मणि प्रयोगस्य विषये बहु तत्रत्य सर्वान् अध्यायान् वयं न पठितवन्तः, किन्तु अस्ति वा सर्वेषां हस्ते इदानीं? समीपे अस्ति वा पार्श्वे? अहं गत्वा नयामि। आनयतु, अस्ति चेत् आनयतु। तत्रत्य किञ्चित् बहु अस्यैव विषयस्य तत्र सम्बन्धः अस्ति। कस्यचित् समीपे नास्ति वा? सर्वेषां समीपे अस्ति वा नास्ति? अस्ति महोदय। न भवत्याः समीपे अस्ति वा? अन्येषां सर्वेषां अस्ति? अस्तु, आनयतु कृपया, आनयतु। अत्र अहं तत्र तस्य वदामि एकनिमिषम्। 870तमे पुटे तत्र प्रायः बहु स्पष्टता भवति। एकनिमिषं, तस्य अत्र मुद्रणमपि स्थापयामि। तदपि आन्लैन् अस्ति वा न वा न जाने। आनीतवन्तः वा सर्वे? आम्। एकनिमिषम्, अत्रापि स्थापयामि। एतत् तत्र 870तमे पुटे पश्यन्तु एकवारं सर्वे। Which one? 78। द्विकोणम् अस्तु। अत्रापि दर्शयन् अस्मि, पश्यन्तु। दृश्यते वा स्क्रीन् मध्ये अपि? तर्हि अत्र पठतु एकवारं गुरुमहोदय, झटित्येव पठामः सर् पठिष्यामः। अध्यापकः शिष्यं प्रश्नं पृच्छति इति वाक्ये अध्यापकः कर्ता, शिष्यं प्रश्नम् इति उभयमपि इदं द्वितीयान्तम् उभे अपि कर्मपदे, क्षम्यतां, पदं द्वितीयान्तम् उभे अपि कर्मपदे एवं एतस्मिन् वाक्ये कर्मद्वयम् अस्ति इत्यतः एतानि वाक्यानि विकर्मकवाक्यानि इति उच्यन्ते इति स्पष्टं खलु? अत्र अध्यापकः पृच्छति, शिष्यं पृच्छति, प्रश्नं पृच्छति, द्वे कर्मपदे इत्येव विषयः। पठतु अग्रे। तत्र एकं विना अन्यं स्थापित्वा समीचीनं भवति चेत् द्विकर्मकः भवति खलु? तत्र प्रश्नमेव तिष्ठति चेत् सत्यं द्विकर्मक धातुः अस्ति चेत् सर्वत्र द्वयोः कर्मणोः प्रयोगः भवतु एव इति नास्ति। एकस्यपि भवितुम् अर्हति। अस्तु। परिगणिताः
दुहादयः षोडशधातवः तदर्थकाञ्च द्विकर्मकाः भवन्ति। अकथितं च इति सूत्रेण यत्र कर्मसंज्ञा विधीयते ते द्विकर्मकाः धातवः भवन्ति। कौमुद्यां ते इत्थं संगृहीताः। तर्हि के द्विकर्मकाः धातवः अत्र कौमुद्यां श्लोकरूपेण उक्ताः इति विषयः। पठतु एतत् स्मरन्ति वा? दुह्याच पचदण्ड रुधि प्रच्छी ची ब्रूषासु जिमत् मुषां कर्मयुक् स्याद् कथितं तथा स्यान्निहृकृष्वहाम् इति। पठतु अग्रे। एतदत्र अवधातव्यम् अध्यापकः प्रश्नं पृच्छति इत्यत्र प्रश्नपदस्य कर्मसंज्ञा फलाश्रयत्वात् कर्तुरीप्सितं कर्म इति सूत्रेण। प्रधानकर्मत्वं कस्य इति इत्युक्ते प्रश्नस्य। अतः एतत् कर्म मुख्यं कर्म इति उच्यते। अध्यापकः शिष्यं प्रश्नं पृच्छति इति वाक्ये शिष्यशब्दस्य कर्मसंज्ञा तु अकथितं च इति सूत्रेण। यद्यपि मुख्य इप्सिततमं नास्ति तथापि अकथितं चेति सूत्रेण शिष्यशब्दस्य अपि कर्मसंज्ञा। अस्तु। अग्रे। अपादानादि विषयैः अविवक्षितं कारकं कर्मसंज्ञं स्यात् इति सूत्रार्थः। एतेन सूत्रेण यस्य कर्मसंज्ञा विधीयते तत् गौणं कर्म इति उच्यते। अस्य सूत्रस्य यत्र प्रवृत्तिः भवति तत्र कर्तुरीप्सिततमं कर्म इति सूत्रेण सिद्धं प्रधानं कर्म अन्यत् भवति एव। तादृशेन कर्मणा युक्तम् अपादानं संप्रदानम् अधिकरणं वा अपादानादित्वेन यत्र न विवक्ष्येत् कर्मत्वेन च विवक्ष्येत् तत्र अकथितं च इति सूत्रेण कर्मसंज्ञा प्राप्यते। इति स्पष्टं खलु? यत्र विवक्षितं नास्ति अपादानं संप्रदानम् अधिकरणं वा तत्र कर्मत्वेन विवक्षा भवितुमर्हति। एतद्वयं दृष्टम्। अग्रे। अतः द्विकर्मकस्थले द्वे कर्मणि भवतः प्रधानं कर्म गौणं कर्म चेति। कर्मणि इति कर्मणि कर्माणि द्विवचनत्वं। अग्रे। प्रधानकर्मणः सर्वदा द्वितीया एव कर्तरि प्रयोगे। गौणकर्मणः तु अपादानाद्य विवक्षायां द्वितीया अपानादि विवक्षायां तु विभक्त्यन्तर प्राप्तिः अपि। इत्युक्ते किं? गौणकर्मणः अपादानादि अविवक्षायां द्वितीया अपादानादि विवक्षा भवति चेत् तदनुसारं कारकत्वं तदनुसारं विभक्ति च। अग्रे। अपादानादि विवक्षायां तु विभक्त्यन्तर प्राप्तिः अपि। विभक्त्यन्तर प्राप्ति इत्युक्ते अन्या विभक्तिः द्वितीया नास्ति। अपादानादि विवक्षायां विभक्त्यन्तर प्राप्ति इत्युक्ते अन्या विभक्तिः। यथा अपादानादि कारकं भवति चेत् अपादानकारकं भवति चेत् पञ्चमी विभक्तिः तावदेव। यद्यपि प्रयोगविषये चिन्तनाय कर्मद्वययुक्तं वाक्यमेव इष्यते, अपादानाद्य विवक्षाकारणातः विभक्त्यान्तरं यत्र प्राप्येत तादृशं वाक्यं न अपेक्ष्यते। तथापि विषयस्पष्टार्थार्थं द्विकर्मकवाक्यानि कर्मसंज्ञाभावे या तत्र किमस्ति या अस्ति वा? कर्मसंज्ञाभावे या विभक्तिः प्राप्येत तद्विशिष्टानि वाक्यानि च अत्र दीयन्ते। तर्हि यद्यपि प्रयोगविषये चिन्तनाय कर्मद्वययुक्तं वाक्यमेव इष्यते, अपादानादि अविवक्षाकारणतः विभक्त्यन्तरं यत्र प्राप्येत तादृशं वाक्यं न अपेक्षिते। तथापि विषयस्पष्टतार्थं द्विकर्मकवाक्यानि अत्र दत्तम् अस्ति इत्येव विषयः अग्रिमे पुटे। यथा अत्र कुत्र महोदय किञ्चित् विवरणम् अत्र यत्र तादृशं वाक्यं न अपेक्षये। अग्रिमे पुटे एव अस्ति भवति। एकनिमिषं तस्य विवरणं किम् इत्युक्ते अग्रिमे पुटे यत्किमपि दत्तमस्ति
तस्य विषये सः विषयः डेस्क्टाप् मध्ये वा डौन्लोड् मध्ये कुत्र गच्छति तत् सर्वं अत्र वाक्यानि दत्तानि सन्ति अपादानादिविशेषैः विवक्षितत्वे वाक्यानि इत्थं सम्भवन्ति गोपालः गोः पयः दोग्धिः अस्माभिः दृष्टं खलु पञ्चमी अत्र गोपालः पयः दोग्धिः कस्मात् गोः याचते वामनः वसुधां याचते कस्मात् बलेः पञ्चमी तादृशवाक्यानि अत्र दत्तानि अपादानादिविशेषे अविवक्षितत्वे वाक्यानि इत्थं सम्भवन्ति तावदेव अयमेव विषयः तत्र यत् पाचकः पात्रे ओदनं पचति समीचीनं न भवति तत्र पात्रम् ओदनं पचति आमां तण्डुलानाम् ओदने तण्डुलान् ओदनं पचति तण्डुलानाम् ओदनं पचति अत्र षष्ठी अपि प्रयुक्तम् अत्र दोषः इति मन्ये ओदनं पचति आम् ओदनं पचति किन्तु ओदनं न भवति चेत् न तत्र वर्तते चेत् पाचकः तण्डुलान् पचति अपि समीचीनमेव सत्यं सत्यं सत्यम् अत्र तण्डुलानाम् ओदनम् इत्युक्ते तत्र किञ्चित् क्लेशः भवितुमर्हति एतादृशं पच धातु अत्र पचतेः किञ्चित् दृष्टम् अस्माभिः गतकक्षायां पच धातुविषये द्वैह्या च पचदण्ड खलु आम् द्वितीयमेव पच धातोः विषये किं दृष्टम् अस्माभिः किञ्चित् न दृष्टं प्रायः कारकद्वितीय पाचकः तण्डुलान् पचति तदेव वदतु पुनरेकवारं महोदय कर्तुरीप्सितमं कर्म तदेव दृश्यते अनन्तरं कोऽपि नास्ति न दृष्टवन्तः महोदय तत्र गतकक्षायां न दृष्टवन्तः खलु पच् धातुविषये न दृष्टं नास्ति तर्हि अत्र एतद् उदाहरणं दत्तं वदतु पात्रे वर्सेस् पात्रं सत्यं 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 तर्हि तादृशम् अत्र उदाहरणं नास्ति तण्डुलानाम् ओदनम् इति अस्ति रैस् कुक्ड् रैस् मेड् आफ् रा रैस् एतद् उदाहरणम् अत्र नास्ति इति भवान् चिन्तयति मम चिन्तनमस्ति अत्र षष्ठी खलु षष्ठीकारकत्वमेव नास्ति प्रायः स्थाल्यां वा पात्रे इति किञ्चित् उदाहरणं भवतु इति मया दृष्टमस्ति तर्हि अन्येषां पश्यन्तु दण्डविषये कर्मधातुविषये ये कर्मपदानि सन्ति कदापि ते षष्ठीविभक्तिं न उपयोगं कुर्मः वा षष्ठीकारकं यदा पठिष्यामः तत्र द्रक्ष्यामः षष्ठीविषये अपि अस्ति किञ्चित् किन्तु प्रायः अत्र अपादान अधिकरण अन्यत्यं सम्प्रदान इत्यस्य विषये दत्तमस्ति प्रायः षष्ठीविषये किञ्चित् क्लेशः एव अस्य चिन्तनम् अनन्तरं कुर्मः यदा षष्ठेः चर्चा भवति दण्डविषये राजा शतं दण्डयति इत्युक्ते दण्डधातोः अर्थः किं पनिश्मेण्ट् शतं दण्डयति अत्र किं गर्गेभ्यः सम्प्रदानं टु होम् और् फ्रम् होम् अपि भवति वा टु होम् दण्डधातोः अस्माकं कृते किमस्ति सम्प्रदानस्य विषये अस्ति वा दण्डस्य विषये सम्प्रदानं शतजनाः गर्गेभ्यः आगच्छन्ति इति वा न दण्डः शतरूप्यकाणि इति जनाः इति न शतरूप्यकाणि दण्डः पनिश्मेण्ट् फैन् इस् द इंग्लिश् तर्हि अत्र सम्प्रदानं अपादानमेव कस्मात् तर्हि गर्गेभ्यः फैन् फ्राम् होम् दण्डधातोः सम्प्रदानविषये अपि नास्ति इति मन्ये प्रायः अपादानत्वमेव
सः धनं स्वीकरोति अतः राजा दण्डयति, हम्म, he imposes 100 penalty, हम्म, obtains it from. गर्गाः अत्र किमपि न प्राप्नुवन्ति। अर्थः कः महोदय? गर्ग हा? गर्ग गर्ग इत्युक्ते किं दत्तमस्ति पश्यन्तु। गर्गान् दण्डं गर्गान् शतं दण्डयति। द्वितीय भवतः प्रश्नः किं? गर्ग इत्यस्य अर्थः कः इति वा? आम्। गर्गः इत्यस्य द्रक्ष्यामः, मयापि न। काइंड ऑफ मेजर इति दत्तमस्ति। किं काइंड ऑफ मेजर न तत् डिक्शनरी मध्ये अन्यापि अर्थः भवतु। गर्गः, these are some classic words that are used like चैत्रः, देवदत्तः, गर्गः। योगशास्त्रे गार्गः इति अस्ति किल महोदय? योगशास्त्रे तत् पदम् अस्ति किल? अस्ति वा? न, मया न पठितं भवति। अत्र किमस्ति? गर्ग इत्यस्य बुल् इति दत्तमस्ति, काइंड ऑफ मेजर। जनाः एव, maybe two bulls from jana eva. There is some being for sure, so from them 100 he obtains. प्रायः अत्र यदि पश्यामः, गर्गेभ्यः पतञ्जलि मुनेः मातुः नाम अपि गार्गी किल? गार्गी वा? तत् भिन्नं महोदय, तत्र गार्गी इति भिन्नं खलु? गार्गी इति भिन्नं, किन्तु गर्गः अपि तादृशमेव किल? एकनिमिषं, यदि गर्गेभ्यः पञ्चमी एव आम् अपादानं प्रायः अन्यत्र। These are some classic examples. If you just even normally Google, you will find references. So for example, यहाँ गौ और बलि से पंचमी हुई, चारु शास्त्री। आम this is good reliable source. गर्गेभ्यः पंचमी शतं दण्डयति। तण्डुलैः ओदनं पचति इति दत्तमस्ति अत्र तृतीयान्तं। तण्डुलान् ओदनं पचति का अर्थ होगा भट्टोजी दीक्षित ने द्विजाचादिति कारिका में पचधातु भी पढ़ी है, पर यह भाष्यकार को सम्मत नहीं है। There's a lot of discussion back and forth between Bhattoji Dikshit and Patanjali Maharaj. This is beyond our pay grade. They're going into the depth of back and forth. When they don't agree, then we poor beings are at a great loss. So, विक्लेदन जिसके दो कर्म उत्पन्न हुए। अस्तु, तर्हि यत्र सुलभता अस्ति तां द्रक्ष्यामः। Mahoday, in this sutram, where does it say which verbs are apadan and which are where? Sampradana? In these examples or? No, in the sutram. सूत्रे तु नास्ति खलु? सूत्रे तु किम् उक्तमस्ति? Are the last four sampradana? न तथा नास्ति। धातुः एव तत्र दत्तम्। You're talking about the Duhyacha Pachadanda, right? Yes. There in the first two quarters, 12 dhatus are covered. Okay. Duhyacha Pachadanda Rudi Prachi Chi Bru Shas Ji Matmusham. These are 12. Right. Then it says Karmayug Syada Katitam Tatha. So there they will get Karmayug Sanya. And then in the last quarter he says Syanni Ra Krush Vaham. So there are 4 dhatus are covered. So total 16. But it did not say that which are specifically sampradhanam and which are apadanam. Nasti. Tada nasti. किन्तु एतेषां यत्र कुत्रापि द्विकर्मकत्वेन उपयोगं भवति तत्र कर्मसंज्ञा अपि भवितुम् अर्हति इति आशयः। तर्हि अत्र अग्रे अवरुणद्धि, अत्र सप्तम्यन्तम् अस्ति खलु। अवरुणद्धि इत्यस्य कः अर्थः?
गोपः ऐ थिङ्क् इट्स् बैण्ड् अवरुणद्धि इत्युक्ते अवरोधनं प्रायः बैण्डिङ्ग् इन् वन् प्लेस् रुद् धातुः अवरुणद्धि प्रायः To surround. अवरुणद्धि टु सराउण्ड् वा besiege, yeah, bind, to capture, confine within, bind, to surround, to confine within. तर्हि अत्र गोपः अवरुणद्धि काम् अवरुणद्धि गाम् कुत्र व्रजे सो अत्र अधिकरणकारकमस्ति यथा कस्यचित् प्रश्न युवि महोदयस्य प्रश्नः आसीत् खलु पाण्डवः कुरुक्षेत्रे युद्धं जयति तत्रापि प्रायः भवितुम् अर्हति यदि नियमं दृष्ट्वा वदामः चेत् अर्जुनः कुरुक्षेत्रं युद्धं जयति इति समीचीनमेव भासते यदि एतादृशानि उदाहरणानि द्रक्ष्यामः चेत् तर्हि अत्र अहमेपि अनन्तरं पुनरेकवारं दृष्ट्वा वक्ष्यामि किन्तु समीचीनमेव भासते एतद् उदाहरणं पश्यन्तु अत्र गोपः गाम् अवरुणद्धि इति स्पष्टं कुत्र व्रजे तस्य किं भवति गोपः गां व्रजम् अवरुणद्धि पृच्छति इति स्पष्टम् एतद् वयं दृष्टं पूर्वमपि पान्तः माणवकात् पन्थानं पृच्छति अवचिनोति इस् टु पिक् वटुः फलानि अवचिनोति कस्मात् वृक्षात् तर्हि वटुः वृक्षं फलानि अवचिनोति व्रजम् इत्युक्ते किम् इति उक्तवान् व्रजः इति प्लेस् खलु देशः अस्ति देशः व्रजस्य विषये कृष्णस्यपि नाम अस्ति खलु व्रजवासी वा किञ्चित् व्रजनगरीयः सः प्रायः तस्य नामानि वदतु ब्रिड्ज् भाषा आमाम् तत्रैव देवकी वासुदेवः यत्र आसन् खलु तत्र Name of the place. Name of the place. तर् अवचिनोति स्पष्टं ब्रूते इत्यपि What's the difference between chinoti and avchinoti? Chinoti is to choose. Avachinoti is to pick. Okay, I see. Okay. You may choose, but then you have to. This is phalani avachinoti, picking fruits. Vrakshat. Brute iti spashtam. Dharmam brute. अधिकार यत्र अधिकरणरूपेण दत्तं व्रजं वा वृक्षं वृक्ष न दत्तं व्रज एव दत्तम् एतत् प्रथमम् उदाहरणम् उदाहरणं न व्रजं व्रजे अधिकरण किल अत्र अधिकरणं सत्यं पञ्चमे वाक्ये आमाम् क्षम्यतां तो अधिकरणरूपेण यत् दत्तं तत् किञ्चित् क्लेशः कुत्र स्थलम् अस्ति तत् वयं सर्वदा सप्तमी अधिकरण विभक्ति एव उपयुज्यं कुर्मः किल सत्यं व्रजम् अवरुणद्धि इति किञ्चित् न श्रुतवन्तः पूर्वम् इत्युक्ते किम् अवरुणद्धि इत्युक्ते बैण्ड् टाय् द कौ गोपः अवरुणद्धि कुत्र इत्येव प्रश्नः कुत्र आमामामां कुत्र इत्यस्य उत्तरे व्रजे इति तर्हि एतस्यापि कारकत्वं भवति क्रियायाः आधारः व्रजः अर्थस्य भिन्नता भवति वा यत्र अधिकरण सप्तमी विभक्ति व्रजे इति उपयुज्यं कुर्मः अत्र व्रजम् इति अस्ति चेत् अत्र अर्थ न सूक्ष्मभेदः इति मन्यन्ते किन्तु प्रायः स्थूलतया किञ्चित् नास्ति अर्थभेदः गोपः गां व्रजे अवरुणद्धि वा गोपः गां व्रजम् अवरुणद्धि समानार्थक एव कुत्रचित्
महोदय, सूक्ष्म अर्थभेद इति श्रुतं। भवत्याः प्रश्नस्य समाधानम् अस्ति वा नास्ति? अस्तु, स्थूल अर्थस्य भिन्नता नास्ति चेत् समानमेव अस्ति चेत् अस्तु। विवक्षितं चेत् तादृशमेव वृक्षं वटुः वृक्षं फलानि अवचिनोति अपि तादृशमेव। He picks the tree. Vatuhu picks the tree. So what is intended is he is picking fruits from the tree. but it doesn't sound natural. Second vibhakti doesn't sound natural. That's because we haven't been using it, na? No, I mean, we say from the tree, right? It is from. It is. That's our mind samskaras are done by English. What can we do? Right. But if some cases might seem natural, like milking a cow. Yes. We don't say milking milk from the milking milk cow. We don't say that, right? So Gopalah gam dogdhi samichinam. Gopalah payam dogdhi paya dogdhi samichinam. Gopalah gam paya dogdhi api sittipi samichinam bhasate samskarena. Asmakam. Padan sounds natural, but anything like where you use second, it just seems kind of twisted. Some cases, like for example, what about second one? Vamanah balim yachate vasudham yachate. He is begging Bali, he is begging Vasudha. What is he begging? Vasudha. From whom? From Bali. So I'm begging Bali. That's also okay. Karmatvena. I'm begging for Vasudha. That's also okay. Some cases I think it's more natural. Right. Makes sense. Like same thing like Dandayati. I'm punishing Gargaz. I'm punishing 100 rupees. Both sound okay, right? Some cases, yeah, it may not sound natural. व्रजम् इति तत्र गावः देशात् बहिः न गन्तुं शक्नुवन्ति तादृशं सः अवरुणद्धि इति वा महोदय? देशात् बहिः न गन्तुं शक्नुवन्ति तादृशं सः अवरुणद्धि इति अर्थः वा? तथैव चिन्तयामः खलु, यत्र कुत्रापि अवरोधनं भवति तत्र तस्य बन्धः एव अभवत् खलु। तर्हि यत्र अधिकरणमस्ति तस्यापि कर्मत्वं नैसर्गिकं न भासते इति अभिप्रायः श्रुतः। अस्तु, एतत् स्पष्टं? संस्कृतभाषायाम् एतादृशम् उपयोगम् अस्ति इति अस्माकं विषयः। ब्रूते इति स्पष्टं? मानव अस्माभिः दृष्टं मानवकाय धर्मं ब्रूते सम्प्रदानं खलु। ब्रूते कस्मै ब्रूते? मानवकाय। तर्हि कर्मत्वेन पिता मानवकं धर्मं ब्रूते। स्पष्टं वा? शास्ति द्विकर्मकधातुः एव सुलभं भवति इत्युक्ते एते सर्वे द्विकर्मकाः। यदा वयं द्विकर्मकधातूनां कर्मद्वयं स्थाप्य उपयोगं कुर्मः चेत् तत्र समीचीनतया भवति, सुलभमपि भवति। आमां, तत्रैव अयं विषयः। द्विकर्मकधातोः द्विकर्मकत्वेन प्रयोगः यत्र भवति तत्रैव एतादृशः प्रश्नः उदेति। प्रधानकर्मस्य कर्मत्वं तु कर्तुरीप्सिततमं कर्म इत्यनेन गौणकर्मस्यापि अन्यकारकत्वं भवितुम् अर्हति, तस्य विकल्पेन कर्मसंज्ञा इति विषयः। शास्ति धर्मं शास्ति मानवकाय स्पष्टम्। अत्र जयति इत्यस्य उदाहरणं चैत्र देवदत्तात् शतं जयति, देवदत्तं शतं जयति। मथनाति इत्युक्ते चर्निंग। आम्, सुरासुरगणः सुधां मथनाति। कुत्र? क्षीरनिधौ। अधिकरणम्। Here it sounds okay. Churning the ocean. Churning nectar. Satyam? मुष्णाति इत्युक्ते किम्?
तत्र अधिकमपि कर्मद्वयम् इति न किञ्चित् अधिकमपि तत्र स्थापयितुं शक्नुमः महोदय। सत्यं सत्यं बहुवचनं। द्विकर्मकं चतुर्कर्मकम् इति। आमामाम्। मुष्णाति इत्यस्य अर्थः Punish. दण्डयति Then तावदेव खलु। शतं मुष्णाति देवदत्तात् देवदत्तं शतं मुष्णाति। अत्र अन्ते ये चत्वारः धातवः तत्र सर्वत्र अधिकरणत्वं दृश्यते। कृषिकः ग्रामे अजां नयति, कृषिकः ग्रामम् अजां नयति। हरति गोप, अत्र हरति इत्यस्य कः अर्थः? टु ड्राग्। to track. आम्, गोपः न तु स्टीलिङ्ग्। गोपः वृषभं गोष्ठे हरति। कर्षति तादृशार्थः समानार्थकः कर्षति। गोपः गोवत्सं गोष्ठे कर्षति। वहति नयति तादृशः एव, सर्वत्र गमनक्रिया न तु स्टीलिङ्ग्। अस्तु, तर्हि एतत् सर्वं स्पष्टम्। Harati same as Nayati. हरति is forceful. Harati has a meaning of forceful, dragging. Vrashabha may not want to go to ghost. Gopaha Vrashabham Goshthe Harati. Nayati doesn't say anything whether there is a will or not. Karshati is more like Harati. Vahati is similar to Nayati. These are all महोदय किमर्थम् अधिकरणं. नास्ति इति उक्तवान्? हरति इति स्टीलिङ्ग् नास्ति, हरति इत्युक्ते अत्र अर्थ तथा नास्ति खलु। अर्थ अत्र यानि उदाहरणानि अत्र सन्ति तत्र तथा नास्ति। गोपः वृषभं गोष्ठे हरति, अत्र स्टीलिङ्ग् इति नास्ति खलु। तर्हि गोष्ठात् हरति इति तत्र द्विकर्मकः न कर्तुं तो भिन्न अर्थः खलु। भिन्न अर्थः तत्र द्विकर्मकं धातु इति मत्वा तत्रापि कर्मद्वयं वक्तुं शक्नुमः वा? प्रायः तत्रापि वक्तुं शक्नुमः। यदि एतादृशानि उदाहरणानि द्रक्ष्यामः तर्हि द्रष्टुं शक्नुमः। किञ्चित् अन्वेषणम् आवश्यकमस्ति सिद्धान्तकौमुद्यां वा अन्यत्र। तादृश किञ्चित् किं वदामः, नियमनम् अस्ति वा न वा इति। केवलं धात्वर्थकाः एव प्रयोगाः भवति अत्र वा अन्ये अपि प्रयोगाः भवितुम् अर्हन्ति इति। अस्तु, स्पष्टमेतावत्। अत्र अन्य एकः विषयः अस्ति, तादृशार्थमेव अत्र दर्शितवान्। पठतु अग्रे, कः पठति? मीनाक्षी विद्यामहोदया पठतु। उपरि अपादान धिविशेषैः विवक्षितत्वे यानि वाक्यानि दत्तानि तानि तत्त्वबोधिनीकार बालमनोरमा कारयोः मतम् अवलम्ब्य स्थितानि। तर्हि यानि वाक्यानि दत्तानि तानि तत्त्वबोधिनीकार कश्चन बालमनोरमाकार कश्चन द्वयोः मतम् अवलम्ब्य स्थितानि। अन्येषां मतभेदः अस्ति। पठतु अग्रे। अत्र नागेशस्य अन्येषां च मतभेदः अस्ति इति वदति। जी महाबलेश्वर भट्टवर्यः कारक नामके पुस्तके किन्तु नागेशादीनां मतम् अत्र न निरूपितम्। कारकं पुस्तकं यत् अस्माभिः यद्वयं पठन्तः स्मः। तर्हि कश्चन नागेशः वैयाकरणः, तस्य किञ्चित् मतम् अस्ति। तद्मतं तत्त्वबोधिनीकार बालमनोरमाकारयोः मतं यदस्ति तस्मात् भिन्नमस्ति। तर्हि अत्र जनार्दन हेगडे महोदयेन नागेशस्य मतम् अनुसृत्य अत्र न दत्तम् इति किञ्चित् अस्ति। तस्य विषये इदानीं चिन्ता मास्तु। नागेशभट्टः एव सिद्धान्तकौमुद्याः रचकः इति वा? भट्टोजी दीक्षितस्य सिद्धान्तकौमुदी, लघुसिद्धान्तकौमुद्याः वरदराजः। सत्यं सत्यं। तर्हि नागेशः भिन्नः।
अग्रे। प्रयोगदृष्ट्या एतेषु वाक्येषु भागद्वयं दोग्धि इत्यारभ्य मुष्णाति इत्यन्तं यावत् प्रथमः भागः। हा, युबि महोदय अत्र दत्तमस्ति। तुह्या च पचदण्डरुधि प्रच्छी ची ब्रू शास् जी मथमुषाम् एते 12 धातवः प्रथमभागे। अग्रे पठतु महोदय। नयति हरति कर्षति वहति इत्येतैः युक्तः तु द्वितीयः भागः। प्रथमस्य भागस्य नाम दुहादयः इति, द्वितीयस्य नाम निहृकृष्वहाः यादयः इति वा इति। तर्हि दुहादयः अनन्तरं यादयः इति दत्तमस्ति। किमर्थं यादयः? अत्र आरम्भे तु नि अस्ति, किन्तु न स्यान्नि इति तु स्यात् तस्य तकारस्य नकारः अभवत्, सन्धिकार्यं। नीर्कृष्वहाः कृष्वहाः यत्र यादयः, तर्हि या धातोः अर्थः अस्ति याति इति, गमनं क्रिया। तस्मात् कारणात् अस्ति वा नास्ति न जाने। याति नीर्कृष्वः एतेषां सर्वेषां धातूनाम् अर्थः अस्ति गमनं। सः अर्थः या धातुः अपि याति। प्रायः तादृशमस्ति वा न वा इति न जाने, किन्तु अत्र किञ्चित् दत्तमस्ति। अग्रे पठतु। कर्मणि प्रयोगे दुहादिषु प्रथमे भागे प्रयुक्तेषु तु गौणकर्मणः प्रथमा भवति। निहृकृष्वहेषु प्रयुक्तेषु तु प्रधानकर्मणः द्वितीया भवति। तथा वचनं गौणे कर्मणि दुह्यादेः प्रधाने निहृकृष्वहाम् इति। तर्हि गतकक्षायाम् अस्माभिः दृष्टं खलु, वामनः बलेः वसुधां याचते, अस्य कर्मणि प्रयोगः किम् इति किम् उक्तम् अस्माभिः? तत्र दोषः जातः अस्माकं। वामनः वसुधा बलिं याचते वसुधाम्, अत्र अस्ति। कर्मणि प्रयोगे किं भवति? वामनेन बलिं वसुधा याच्यते इति अस्माभिः उक्तं खलु। तर्हि तद् दोषाय। किमर्थम् इत्युक्ते ये 12 धातवः सन्ति दुहादयः, तत्र गौणे कर्मणि गौणकर्मणस्य भवति प्रथमा, न तु प्रधानकर्मस्य। अस्तु, तर्हि बलिः वसुधां याच्यते। सत्यं। कर्मणि प्रयोगे प्रथमभागः गौणकर्म प्रथमा भवति वा? गौणकर्मणः प्रथमा भवति। तर्हि अत्र 16 धातवः, तत्र प्रथमतः 12 पर्यन्तं ये धातवः दुह धातुतः आरभ्य मुष् धातुपर्यन्तं प्रथमगणः, द्वितीयगणः अन्ते दत्ताः 4 धातवः द्वितीयगणः। प्रथमे गणे कर्मणि प्रयोगे गौणकर्मणः प्रथमा। केवलं द्वितीये गणे यत्र ये 4 धातवः, तेषां कर्मणि प्रयोगप्रसङ्गे प्रधानकर्मणः प्रथमा विभक्तिः इति नियमः। तर्हि अत्र किं भवति? प्रधानकर्म अत्र याचते इत्यत्र वसुधा इति, तस्य कर्मणि प्रयोगे प्रथमा न भवति। वामनेन बलिः वसुधां याचते इति समीचीनम्। वामनेन वसुधा याचते बलिम् अत्र दोषाय। स्पष्टं वा? अत्र अयं नियमः। गौणे कर्मणि दुह्यादेः प्रधाने, गौणे कर्मणि दुह्यादेः एकं वाक्यं, प्रधाने निहृकृष्वहाम् एतेषां 4 धातूनां भिन्ना योजना। तत्र प्रधानकर्मणः प्रथमा विभक्तिः।
अंशस्य अस्य स्पष्टतार्थं द्विकर्मकवाक्यानां कर्मणि-प्रयोगरूपाणि वर्तमाने प्रदर्श्यन्ते। अत्र अग्रिमे पुटे दत्तमस्ति। अत्र एव मतभेदः अस्ति वा महोदय? न जाने, मतभेदस्य विषये इदानीं चिन्ता मास्तु महोदय। यत्र सर्वेषां मतम् एकमेव अस्ति तस्य पठनं कुर्मः। अनन्तरं PhD अवसरे मतभेदस्य विषये। तर्हि अत्र एकनिमिषं स्थापयामि पुनरेकवारं। ओहो, I have to not change it. अस्ति अत्र अस्ति। अत्र स्मिता महोदय अस्ति वा? आं महोदय। पठतु महोदय। गोपालः गां पयः दोग्धि, गोपालेन गौः पयः दुह्यते। किं भवत् अत्र निरूपणं करोतु एकवारम्। अत्र गोपालः कर्ता, कर्तरिप्रयोगे, अतः कर्मण्यां तृतीया विभक्त्यां भवति गोपालेन इति। अस्यैव पुनरेकवारं निरूपणं करोतु। अत्र यदि कर्म विवक्षितं नास्ति तर्हि किं भवितुमर्हति? सामान्यतया वदामः तर्हि किं? गोपालः पयः दोग्धि, कस्मात्? गोः। तर्हि गोपालः गोः पयः दोग्धि। गोः, न तु गौः। गौः इति प्रथमा विभक्ति, पञ्चम्यन्तं गोः। तर्हि गोपालः गोः पयः दोग्धि इति अपादानत्वे तस्य पर्यायेण कर्मत्वं भूत्वा गोपालः गां पयः दोग्धि कर्तरिप्रयोगे। तस्य कर्मणि प्रयोगे किम् इति अत्र दत्तमस्ति। वदतु। अत्र पयः तु प्रधानकर्मः भवति। उत्तमम्। अतः तत् प्रथमायां भवति। न भवति। पयः प्रधानकर्म अस्ति, किन्तु आरम्भे ये 12 धातवः सन्ति तत्र किं भवति? कर्मणि प्रयोगे गौणकर्मणः प्रथमा, न तु प्रधानकर्मणः। गौः गाम् इति गोः यद् भवति तत् प्रथमायां भवति। सत्यं। गां भवतु वा गोः भवतु कर्तरिप्रयोगे, तस्य स्थाने कर्मणि प्रयोगे गौः इति प्रथमान्तं रूपम्। किमर्थम् इत्युक्ते द्वितीयान्तमेव भवति, तिष्ठति यथा पूर्वम्। किमर्थम् इत्युक्ते पयः इति प्रधानकर्म। तावत्। अग्रिमस्य वदतु। वामनः बलिं वसुधां याचते। अत्र वसुधा प्रधानकर्म भवति, अतः तत् द्वितीयायामेव तिष्ठति। बलि शब्दः गौणकर्मः, अतः तत् प्रथमायां भवति कर्मण्याम्। उत्तमम्। अस्य पर्यायेन किं भवितुमर्हति यदि कर्म? बलि पञ्चम्यां बलेः वसुधां याचते इति। उत्तमम्। अग्रिमस्य। पाचकः तण्डुलान् ओदनं पचति। अत्र ओदनं प्रधानकर्मः, अतः द्वितीयाम् एव भवति। तण्डुलान् गौणकर्मः, तत्तु प्रथमायां भूत्वा तण्डुलाः इति भवति कर्मण्याम्। उत्तमम्। अग्रिमम्। राजा गर्गान् शतं दण्डयति। अत्र शतम् इति प्रधानकर्मः, द्वितीयाम् एव भवति। गर्गान् गौणकर्मः, अतः एव प्रथमायां भूत्वा गर्गाः इति कर्मण्यां भवति। अस्य पर्यायेन किं भवितुमर्हति? गर्गेभ्यः। उत्तमं। राजा गर्गेभ्यः शतं दण्डयति इति पञ्चम्यन्तं। तद्
अविवक्षित्वं भवति चेत् कर्म विवक्षित्वं भूत्वा गर्गान् इति। शतं धनम् इति न स्वीकरोमि, किञ्चित् ताडनम् इति तत्र तर्हि किम्? शतवारं ताडयति इति, दण्डयति इति वा? तर्हि दण्डयति इति ताडनम् एव दण्डनं भवति। तर्हि पञ्चमी न भवति तत्र, चतुर्थी भवति। चतुर्थी भवेत्। आमां भवितुमर्हति। आम्। अग्रे गुरुमहोदय, पञ्चमीतः पञ्चमम् आरभ्य अष्टमं पर्यन्तं पठतु। वाक्यं किम् अस्ति? पर्यायरूपं किं भवितुमर्हति? प्रधानकर्मत्वं कस्य, गौणकर्मत्वं कस्य, परिवर्तनं भूत्वा कर्मणि प्रयोगे किं किम् इत्यस्य निरूपणम्। अस्तु। गोपः गां व्रजम् अवरुणद्धि। तत् गां प्रधानकर्म भवति, व्रजः गौणकर्म भवति। तत् कारणात् व्रजः प्रथमविभक्त्यान्तं भवति, व्रजः भवति, गामेव तिष्ठति। तत्र गोपेन गां व्रजः अवरुध्यते। पर्यायरूपं किम्? तत् निरूपं भवति गां गोपः गां व्रजं व्रजे अवरुणद्धि इत्यपि भवितुमर्हति। अधिकरणत्वम् इति स्वीकुर्मः चेत्, व्रजस्य अधिकरणत्वं स्वीकुर्मः चेत् गोपः गां व्रजे अवरुणद्धि। अग्रिमस्य पान्तः माणवकं पन्थानं पृच्छति। तस्य पर्यायरूपं पान्तः माणवकात् पञ्चमी भवति, माणवकात् पन्थानं पृच्छति। तर्हि यस्य पदस्य पर्यायरूपं भवितुमर्हति तत् गौणकर्म। अस्तु। तत्र माणवकः प्रथमं भवति। अत्र द्वयोः विकल्पयोः यत् पदं यथावत् तिष्ठति तत् प्रधानकर्म इत्यपि चिन्तयितुं शक्नुमः। तर्हि एतेन किं सिद्धं? पन्थानम् इत्यत्र महोदय, पञ्चमे उदाहरणे व्रजम् इति साधनमपि अवरुणद्धि इति तत्र साधनरूपेण अपि कर्तुं शक्नुमः। न, व्रज इति देश एव भवति। सः देशमेव उपयुज्य सः अवरुणद्धि इति न वक्तुं शक्नुमः वा? इत्युक्ते किं? तस्मिन् देशे अवरोधनं खलु? तत्र साधनम् इति न चिन्तयितुं शक्नुमः वा? कथं वा चिन्तयामः खलु? व्रजेन कथं देशेन? व्रजः एव तादृश बार्डर् किमपि अस्ति किल, देशस्य बार्डर् किमपि, तस्मात् कारणात् एव अधिकरणं खलु? तस्मात् कारणात् एव अधिकरणं तस्मिन् देशे। अस्तु। अग्रिमस्य। वटुः वृक्षं फलानि अवचिनोति। तत्र फलानि पर्यायी किं? पर्यायरूपं पर्यायरूपं अस्तु। वटुः वृक्षात् फलानि अवचिनोति। तर्हि प्रधानकर्म फल भवति, फलानि भवति। उत्तमं। गौणकर्म वृक्षः भवति। तर्हि कर्मणि प्रयोगे वटूना वृक्षः फलानि अवचीयते। कस्य प्रथमविभक्ति? वृक्षशब्दस्य प्रथमविभक्त्यान्तं शब्दः तस्य वृक्षः भवति। गौणकर्मणः। गौणकर्मणः फलानि तावदेव तिष्ठति। पिता माणवकं धर्मं ब्रूते। पिता माणवकाय धर्मं ब्रूते। तत्र धर्मम् इति प्रधानकर्म भवति। धर्मम् एव तिष्ठति। माणवकः तस्य परिवर्तनं भूत्वा कर्मणि प्रयोगे पित्रा माणवकः धर्मम् उच्यते। बहु उत्तमं, बहु उत्तमम्, उत्तमं। तर्हि अग्रे के सन्ति? युबि महोदय प्रयत्नं करोति वा? गुरुः माणवकं धर्मं शास्ति। गुरुः माणवकाय धर्मं शास्ति। धर्मं प्रधान
कर्म हम्म, तेन कारणेन कर्मणि प्रयोगे तथा एव तिष्ठति हम्म, धर्मं माणवकं प्रथमा अस्ति माणवकः हम्म, कर्मणि प्रयोगे उत्तमम्। अग्रे चैत्रः देवदत्तं शतं जयति हम्म, जयति शतम् इति प्रधान कर्म अस्ति किमर्थं पर्यायरूपं वदतु, तेन स्पष्टता भवति खलु। चैत्रः देवदत्तात् शतं जयति इति पर्यायरूपम् उक्तवान् वा महोदय? अस्तु। अग्रे तेन कारणेन शतं तथा एव तिष्ठति द्वितीय रूपे देवदत्तं तस्य प्रथमविभक्ति देवदत्तः। उत्तमम्। अग्रे सुरासुरगणः सुधां क्षीरनिधिं मथ्नाति। सुधाम् इति प्रधान कर्म अस्ति। तर्हि पर्यायरूपं वदतु आरम्भे। पर्यायरूपं सुरासुरगणः सुधां क्षीरनिधौ मथ्नाति, सप्तम्यन्तम् अधिकरणत्वेन। तर्हि क्षीरनिधिः इत्यस्य भिन्नं रूपं प्रथमा अस्ति क्षीरनिधिः, अत्र द्वितीया, क्षीरनिधौ इत्यत्र सप्तमी। तर्हि तस्मात् कारणात् क्षीरनिधि शब्दः गौणकर्म। द्वे अपि विकल्पद्वयं खलु। सुरासुरगणः सुधां क्षीरनिधौ मथ्नाति इति एकम्। अत्र दत्तं नास्ति, पूर्वस्मिन् पुटे दत्तमासीत् खलु। तर्हि तेन सिद्धं किं भवति? सुधा इति प्रधानकर्म, क्षीरनिधि इति गौणकर्म इति सिद्धं भवति। तेन कारणेन सुधां तथा एव तिष्ठति। सत्यम्। क्षीरनिधिं तस्य प्रथमा अस्ति क्षीरनिधिः। उत्तमम्। अन्तिमं चैत्रः देवदत्तं शतं मुष्णाति। शतं प्रधान कर्म अस्ति। चैत्र देवदत्ताय शतं मुष्णाति। देवदत्तात् देवदत्तात् पूर्वस्मिन् पुटे पश्यन्तु, तत्र विकल्पद्वयम् आसीत् खलु। यथा दण्डयति आसीत् खलु। राजा गर्ग्यभ्यः शतं दण्डयति, तथैव अत्र चैत्रः देवदत्तात् शतं उष्णाति। शतं तथा एव तिष्ठति। देवदत्तं प्रथमा विभक्ति देवदत्तः। अग्रे जे.के. महोदय, अन्तिमचतुर्णाम्। कृषिकः ग्रामम् अजां नयति। कृषिकः ग्रामे अजां नयति। उत्तमं। तर्हि गौणकर्म किम्? गौणकर्म अस्ति अजः। न, कस्य परिवर्तनं भवति? तत् गौणकर्म खलु। ग्रामे। तर्हि ग्राम इति गौणकर्म। अजा तथा एव तिष्ठति कर्मणि प्रयोगे। अजा इति प्रथमा विभक्ति अजां। किमर्थं? प्रधानकर्मणः प्रथमकर्म अस्ति। प्रधानकर्म अजा, गौणकर्म ग्राम। कर्मणि प्रयोगे कस्य प्रथमा? प्रधानकर्मणः वा गौणकर्मणः? गौणकर्मणस्य। सत्यं, किन्तु तादृशनियमः एतावत्पर्यन्तमेव अस्ति। अयं त्रयोदशम् उदाहरणं खलु। नी धातोः नीति अन्ते ये चत्वारः धातवः तेषु अस्ति। तस्मात् कारणात् अत्र किं भवति? प्रधानकर्मणः प्रथमा। तर्हि अजाम् इत्यस्य स्थाने अजा। अत्र भेदः जातः। इतः परं भेदः दृश्यते। प्रधानकर्म द्वितीया भवति।
प्रधानकर्मणः प्रथमा विभक्तिः कर्मणि। अन्ते ये चत्वारः धातवः नी र कर्ष कृष्वः इत्येतेषां प्रयोगे कर्मणि प्रयोगे प्रधानकर्मणः प्रथमा। ये दुहादयः 12 धातवः तत्र कर्मणि प्रयोगे गौणकर्मणः प्रथमा। न तु प्रधानकर्मणः। दिस इज काउंटर इंटुइटिव। सत्यं? नियमः अस्ति। अत्र दोषेण दत्तं वा? किम्? अत्र पूर्वस्मिन् पुटे कृष्वहेषु प्रयुक्तेषु तु प्रधानकर्मणः द्वितीया भवति। समीचीनमेव किल? न न न न न भवती किं वदति? पूर्वस्मिन् पुटे 78 आमां द्रक्ष्यामः। प्रधानकर्मः एव तत्र द्वितीया भवति किल? तदेव महोदय अपि वदति इदानीं। न न दोषः अस्ति तत्र। सत्यं। कर्मणि प्रयोगे दुहादिषु प्रयुक्तेषु गौणकर्मणः प्रथमा, नीर् कृष्वहेषु प्रयुक्तेषु तु प्रधानकर्मणः प्रथमा इति वक्तव्यमासीत्। दोषः अस्ति, टङ्कनदोषः। कुत्र महोदय? समीचीनमेव दृश्यते। न न न पूर्वस्मिन् पुटे 79 पेज्। आम्। तत्र अन्तिमे भागे किं दत्तमस्ति? कृष्वहेषु द्वितीये भागे प्रयुक्तेषु तु प्रधानकर्मणः द्वितीया भवति। अत्र पश्यन्तु, अत्र पश्यन्तु, अत्र प्रधानकर्म किमस्ति? अजा वा ग्रामम्? अजा। अजायाः किम् अभवत् तत्र? प्रधानकर्मः प्रथमा अभवत्। न तु द्वितीया खलु? तदेव उक्तमपि किल? किं वदति भवती? किं लिखितमस्ति तत्र? द्वितीयभागकर्मणः अस्ति कृष्वहेषु। आम्। अत्र प्रधानकर्मणः प्रथमा भवति। प्रथमा भवति खलु? किन्तु तत्र लिखितं किम् अस्ति? प्रधानकर्मणः किं लिखितं तत्र? द्वितीया लिखितं। ओ, गौणकर्मणः प्रथमा भवति इति अस्ति तत्र, अनन्तरं द्वितीया भवति इति प्रधानकर्मणः। आम्। गौणकर्मणः प्रथमा दुहादिषु, प्रधानकर्मणः प्रथमा नीर् कृष्वहेषु। स्पष्टं वा? गुड कैच। गुड कैच, वेरी गुड कैच विद्या महोदय। अग्रे किं महोदय? गोपः वृषभं गोष्ठं हरति। पर्यायी? गोपः वृषभं गोष्ठे हरति। उत्तमं। प्रधानकर्म किम्? प्रधानकर्मं वृषभम्। उत्तमं। गौणकर्म? कर्म गोष्ठः। तर्हि अत्र एतेषु चतुर्षु धातुषु कस्य प्रथमा कर्मणि? प्रधान विषयस्य प्रथमा विभक्ति प्रधानकर्मणः। तर्हि वृषभ प्रधानकर्म तस्य प्रथमा वृषभ अस्ति। गोपः गोवत्सं गोष्ठं कर्षति। गोपः गोवत्सं गोष्ठे कर्षति। गोष्ठे इति गौणकर्मणः, गोवत्सम् इति प्रधानकर्मः। गोवत्सं प्रधानकर्मः, तस्य प्रथमा विभक्ति भवति गोवत्सः। बहु उत्तमम्। अन्तिमोदाहरणे कृषिकः अजापुत्रं नगरं वहति। कृषिकः अजापुत्रं नगरे वहति। नगरे वहति। नगरम् इति गौणकर्मः, अजापुत्रम् इति प्रधानकर्मः। अजापुत्रं तस्य प्रथमा विभक्ति भूत्वा अजापुत्रः भवति। कर्मः इति नास्ति, कर्म एव किल महोदय? आमाम्। कर्म, कर्म, कर्मणि, कर्माणि नपुंसकलिङ्गपदं नकारान्त। कर्मः इति नास्ति। कर्मणः इति षष्ठ्यन्तं वा पञ्चम्यन्तं कर्म। आमाम्। अस्तु, तर्हि एतावत् सर्वं स्पष्टं?
कक्षाद्वयम् अस्य विषये एव अस्माभिः यापयितः। कश्चन प्रश्नः अस्य विषये? अग्रिमः विषयः अग्रिमायां कक्षायाम् एव सारयामः, अग्रे सारयामः। किं चिन्तयन्ति सर्वे? आम् महोदय। एतेन लाभः अस्ति वा न वा एतत् सर्वं ज्ञात्वा? लाभः अस्ति। उत्तमं। स्थगयामः तर्हि अत्र। अन्यः प्रश्नः नास्ति चेत् स्थगयामः। अन्तिमां प्रार्थनां। महोदय, हा, अत्र वदतु। व्रजम् इत्यत्र कौषेड् इति अपि अर्थः अस्ति। व्रजः इत्यस्य वा? आम्। आमां, तर्हि अस्तु। तर्हि कश्चन देशः एव, नगरं नास्ति। one general question. Maybe I'll refer it in the next class if that is okay. I think. No, you can tell at least what's the question. I think my question was about this book we have. Prayoga Vistara? No, not Prayoga Vistara. Our Karakam. Dhatu part. Dhatu part, okay. In there, the Dhatoho, only the thing pratyay, only first lakar is given, lat lakar, ekvachan. Where can we find, rest of them? each of those dhatus for the other lakars? They're very, very simple. Once you've understood the process for the lat lakar ekavachana rupam, rest is straightforward, is her hypothesis. Okay. Yeah, that's what she said, but Yes. she doesn't present them, right, anywhere. She has presented at the beginning, so I'll probably tell you how to interpret that. But if you wanted to quickly see the process that she is describing, the best source is ashtadhyayi.com. I don't know if you had a chance to look at their process work. Like, tell me a dhatu. Pick any dhatu. Kru dhatu lit lakar, for example. Very good. Very good. So if you pick kru dhatu, dukra irkalo pratame. Yeah. Kutra asti atra. So she leaves it at karoti, and that's it, right? And it gives anga, then it gives. No. एक मिनट. डुक्रोई करने करो. हाँ. अत्र let's say आत्मनेपदी और परस्मैपदी. Let's say Atmane, just to make it complex. Lit lakar करो. Which lakar you said? Lit? Lit lakar. Okay, so lit lakar, if you go over here, and let's say dvivachana, madhyama purusha. Okay? You click on this, and you'll get the entire prakriya here. Oh, Mahodaya, तत्र बहवः दोषाः सन्ति. अस्तु दोषाः भवेयुः. प्रक्रिया तु अस्ति खलु? प्रक्रिया अस्ति किन्तु दोषाः. सत्यं, बहु उत्तम अभिप्रायः भवति. It gives the final rupam. It gives all the process also. It gives the process also. That's what you're saying, right? Are you seeing or not what I'm showing on the screen? I see the chakre for lit lakar. Chakra, when I clicked on chakra 2 on the right hand side, it opened up this panel. Did you see that? This whole thing? Are you not seeing my full screen? No, I'm seeing the full screen. Okay, yeah, it opens up that panel. Yeah. So this here, it's like from the dhatu to all the way the final form, how it arrived. That process is given here. So this same process is explained in Pushpa Dikshit's book. Oh, it is explained how. Yes. And not for all lakaras, like not for lit, probably not. I think she covers the sarvadhatuka lakara. Sarvadhatu only. Sarvadhatu. Correct. If that was your question, then yes. For lit lakaras and all, I think we have to dig up more. But for all those four, for Atmane Parasmai, although later she gives only example of the Prathama Purusha Ekavachana, you can click on the others and you'll get the prakriya over here. Okay, the process how like cha gets added in front of chakre, it becomes lit lakar. Yes. It's given here in this. Ashtadhyayi.com. Yep. And there are some defects here clearly, but I think it's. इदानीं कार्यं करोति. Satyam. Revamping. Astu.
Very good. Oh, so this online, the one that we have published on Ashtadhyayi, it gives the process also. Yes, you click on any of these forms. These are all hyperlinks. Oh, You click on Karoti, for example. got it. On the Okay. right hand side, it will open the panel. It will tell you all. Okay, tip the z, tip what happens with tip na halantyam pakarasya lopah ti vyavashishyate sarvadhatuka ardhatukoyoho tasmat karanat gunakaryam bhavati कृत्यस्य स्थाने कर सर्वमस्ति अत्र. प्रयोगः वाक्यम् उदाहरणमपि दत्तम् अस्ति किल तत्र प्रयोगः इति प्रयोगः अत्र वा tab अस्ति किल प्रयोगः प्रक्रिया अनन्तरं प्रयोगः न तत्रापि अस्ति अत्रापि अस्ति. Wow, that opens up a whole new it's chapter altogether. it's amazing. Now he has added also for words subantanam vishay api atra asti. अहमेव कृतवती. Uttama, It's uttama. awesome. I did not know. I was struggling, and for especially Ardhadhatuk Lakaraha, the one other than the main four. That's also here. Yes. Oh, it's also here. Okay. Shailaja Mahodaya is helping him quite a bit, as he was mentioning. This is coming up very well. Even if there are defects and all, I think we should really start using this site. And there's this nice feedback option. If you ever see an error, typo or anything, you open it up. You know, if you feel like you really care about privacy, you don't have to tell your name and all. You can just put the message. It already has a context, like this feedback is about this dhatu. You don't have to type that. You just type your message. And the team behind this is pretty active. 2-3 days at most, you will get a reply back with the errors fixed. Oh, great. So, Mother, you are also engaged in the team? No. I'm sometimes engaged in providing feedback. Shailaja is engaged in the other side, behind the scenes. Yeah. Okay. Awesome. Very nice. Thank you. अस्तु स्थगयामः अत्र. Um, तर्हि अन्तिमां प्रार्थनां विद्यामहोदय करोति वा? ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्. ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते. ॐ शान्ति शान्ति शान्तिः. हरिः ओम श्री गुरुभ्यो नमः. हरिः ओम. हरि ओम. तर्हि गृहपाठरूपेण प्रयोगविस्तर इति पुस्तके ये अभ्यासाः सन्ति खलु अस्मिन्नेव अध्याये, कृपया तान् कुर्वन्तु गृहपाठरूपेण. अष्टमोऽध्याये I think we looked at the first 2-3 pages, then Abhyasa 87 until in this book there are not that many, maybe another 2-3 pages till 92. तान् कृपया गृहपाठरूपेण कुर्वन्तु. Then again the Nijantanam Karmani Prayoga, next chapter over here, that is related to what we will cover next in Karakam. So we'll use this in parallel. So I want to make sure this book which we started and didn't quite finish, now is the time to tie it back all together. Till 84, right? No, 92. So whatever is rest of the chapter basically. What we covered were first 3 pages, the remaining one are Abhyasaha, Tan Grahapata Rupena Kurvantu. Astu? धन्यवादः. पुनर्मिलामः. धन्यवादः. धन्यवादः.